साक्षि देव्यं बतवार्द्रदृष्ट्या मूकस्वयं मूककविर्यथासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयार्द्रे उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरी उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु शृणोषि कश्चिद्ध्वनिरुत्थितं तं मृदङ्गभेरीपटगानगानां वेदध्वनिं शिक्षितभूसुराणां शृणोषि भद्रे कुरु सुप्रभातम् शृणोषि भद्रे ननु शङ्खघोषं वैतालिकानां मधुरं च गानं शृणोषि मातः पिककुक्कुटानां ध्वनिं प्रभाते कुरु सुप्रभातम् मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः दृष्टुं त्वदीयवदनं भगवान् दिनेशो ख्यायाति देवि सदनं कुरु सुप्रभातम् पश्याम्ब केचिद्धृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काश्चित् शुभाङ्ग्यो ननुवाद्यहस्ताः तिष्ठन्ति तेषां कुरु सुप्रभातम् भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुं महेशदयिते स्तुतिपाठकास्त्वां तिष्ठन्ति देवि समयं तव काङ्क्षमाणाः उत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातम् मातर्निरीक्ष्य वदनं भगवान् त्वदीयं नैवोत्थितः शशिधिया शयितस्तवाङ्गे सम्बोधयासु गिरिजे विमलं प्रभातं जातं महेशदयिते कुरु सुप्रभातम् अन्तश्चरन्त्यास्तव भूषणानां झल् झल् ध्वनिं नूपुरकङ्कणानां श्रुत्वा प्रभाते तव दर्शनार्थी द्वारिस्थितोऽहं कुरु सुप्रभातम् वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्भा त्वं वरडम्बरं गिरिसुता गङ्गा च गङ्गाजलं कालीतालयुगं मृदङ्गयुगलं बृन्दा च नन्दा तथा नीला निर्मलदर्पणं धृतवती तासां प्रभातं शुभम् उत्थाय देवि शयनात् भगवान् पुरारिः स्नातुं प्रयाति गिरिजे सुरलोकनद्यां नैको हि गन्तुमनघे रमते दयार्द्रे उत्तिष्ठ देवि शयनात् कुरु सुप्रभातम् पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् बहवस्तवाग्रे तेषां जनानां कुरु सुप्रभातम् लावण्यशेवधिम् अवेक्ष्य शिरं त्वदीयं कन्दर्पदर्पदलनोऽपि वशं गतस्ते कामारिचुम्बितकपोलयुगं त्वदीयं द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम् गाङ्गेयतोयमवगाह्य मुनीश्वरास्त्वां गङ्गाजलै स्नपयितुं बहवो घटां च धृत्वा शिरस्सु भवतीम् अभिकाङ्क्षमाणाः द्वारि स्थिता हि वरदे कुरु सुप्रभातम्
मन्दारकुन्दकुसुमैरभिजाति